ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। मम नाम रामराज उपाध्यायः। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य पौरोहित्य विभागे उपाचार्योऽस्मि। सामगानानि इति विषयम् अवलम्ब्य भवतां पुरतः समुपस्थितोऽस्मि। अस्मिन् सामगानानां परिचयः तथा च सामगानानां वैशिष्ट्यं भविष्यति। यतोहि सामगानस्य महत्त्वं ख्यापितम् अस्ति। साममन्त्राणाम् अस्मिन् गायनं भवति। अनेन गानेन देवाः प्रसन्नाः भवन्ति। अत्र मन्त्राणां गायने के विषयाः अत्यावश्यकाः, एतेषां सर्वेषां विषयाणाम् अत्र विवेचनं भविष्यति। आदौ प्रस्तावना। सामसंहितायां साममन्त्राणां गायनस्य विधिः प्रतिपादितोऽस्ति। तेन गायनेन देवाः प्रसीदन्ति। देवानां प्रसादनस्य आवश्यकता विद्यते। यतोहि लिखितमस्ति दैवाधीनं जगत्सर्वं मन्त्राधीना तु देवताः ते मन्त्राः ब्राह्मणाधीना तस्मात् ब्राह्मण देवता। पुरा सामवेदस्य ऋत्विजः साममन्त्राणां गायनं कुर्वन् आसन्। अर्वाचीनेऽपि यत्र यागादिकाः भवन्ति तत्र सामवैदिकाः यज्ञमण्डपस्य पश्चिमदिशायां स्थित्वा सूक्तानि पठन्ति। अतः सामगानानि अत्यावश्यकानि सन्ति। सामगाने मन्त्राणाम् उपरि स्वरारोहणं कृत्वा गानविधिना गायनं क्रियते। सामस्वराः। सामस्वराणां विषये नारदीय शिक्षायां प्राप्यते। सप्तस्वरा त्रयो ग्रामाः मूर्छनास्त्वेकविंशतिः ताना एकोनपञ्चाशत् इत्येतत् स्वरमण्डलम्। सामगाने सप्तस्वराः प्रयुज्यन्ते। एभिः स्वरैः सह आधुनिक भारतीय संगीत स्वरावल्याः तोलनं कर्तुं शक्यते। यथा कृष्टः, अस्य नाम अतिकृष्टः अपि अस्ति। अत्र आधुनिक स्वरावलिः पंचमः संकेतः अस्ति प। प्रथमः स्वरः अस्ति तर्हि तस्य आधुनिक स्वरावलिः मध्यमः संकेतः अस्ति म। सामस्वरावलिः अस्ति द्वितीयः, तस्य आधुनिक स्वरावलिः गान्धारः संकेतः ग। तृतीयः ऋषभः संकेतः रे। चतुर्थः षड्जः संकेतः स। पंचमः निषादः संकेतः नि। षष्ठः धैवतः संकेतः ध। सप्तमः पुनः पंचमः संकेतः प विद्यते। अनेन प्रकारेण सामगानस्यारम्भः कृष्टेन दृश्यते। परञ्चास्मिन् विषये आचार्याणां मतमस्ति सामगानस्यारम्भः कृष्टेन मा कुर्वन्तु। सामगाने श्रुतयः भवन्ति। हृदयस्वोर्ध्वभागे 22 तिर्यकनाड्यः सन्ति। येषाम् उपरि वायवाघातेन 22 ध्वन्यः
उत्पाद्यन्ते तद्विगुणितं द्वाविंशतिः ध्वन्यः कंठेन उत्पद्यन्ते तद्विगुणितं शिरेण उत्पद्यन्ते ध्वनीनां संज्ञा श्रुतिः वर्तते प्रकारेणानेन शरीरे षट्षष्टिः श्रुतयो भवन्ति प्रथम चतस्रिभिः श्रुतिभिः षड्जस्वरस्य पंचषट्सप्तिभिः श्रुतिभिः ऋषभस्य अष्टौ नवभिः श्रुतिभिः गान्धारस्य दशतः त्रयोदशभिर्यावत् मध्यमस्य चतुर्दशतः सप्तदशभिर्यावत् पंचमस्य अष्टादशतः विंशतिभिर्यावत् श्रुतिभिः धैवतस्य एकविंशतिः द्वाविंशतिभिर्यावत् निषादस्योत्पत्तिश्च भवति येषां स्वराणां संज्ञा प्रकृतिस्वरो अस्ति यद्यपि स्वराणाम् उत्पत्तिः द्वे तिस्रः चतस्रिभिः ध्वनिभिः भवन्ति परञ्चायं स्वरः कस्मिन्नपि नियते स्थले तिष्ठति अस्य नाम स्वरस्थानम् अस्ति सर्वासां श्रुतीनाम् अंतर्भावः पंचसु क्रियते यस्य नाम जात्यो भवति मृदुः अस्य कृते विशिष्टं संकेतं नास्ति मध्यमा अस्योच्चारणं संप्रदाय सिद्धम् अस्ति आयता अस्य श्रवणं ह्रस्वेषु दीर्घेषु वा अक्षरेषु न भवन्ति दीप्ता कृष्टा अनन्तरे द्वितीय स्वरस्य वर्तमाने दीप्ता श्रुति भवति करुणा अनन्तरं कृष्टम् अस्ति तत्पूर्वं करुणा श्रुति भवति ग्रामाः त्रयो ग्रामाः भवन्ति एकस्मिन् आधारे सप्तस्वराणां समूहः ग्रामो भवति षड्जस्याधारोपरि येषां स्वराणाम् उत्पत्तिः भवन्ति तेषां समूहः षड्जग्राम अस्ति मध्यमस्याधारोपरि येषां स्वराणाम् उत्पत्तिः भवति तेषां समूहः मध्यम ग्राम अस्ति गान्धार ग्रामस्याधारोपरि येषां स्वराणाम् उत्पत्तिः भवति तेषां समूहः गान्धार ग्राम अस्ति मूर्छना एकस्वरेण आरम्भः कृत्वा क्रमशः सप्तमं स्वरं यावत् आरोहं कुर्यात् तत्पश्चात् तेनैव प्रकारेणावरोहः मूर्छना भवति प्रत्येकस्मिन् ग्रामे प्रतिस्वरेणारम्भे सति सप्तमूर्छनाः भवन्ति अंशस्वराः रागानां विस्तारकरणे किञ्चित् कालं स्थिरं भूयते अस्यैव नाम अंशस्वरोऽस्ति स्थायी स्वरोऽप्ययमेव सामगाने सप्त प्रकृतिस्वराः भवन्ति तदवत् सप्त विकृतिस्वराः अपि भवन्ति विकृतस्वराणां नामानि प्रेङ्ख नमन विनत कर्षण अत्युत्क्राम संप्रसारण इत्यादीनि सन्ति प्रेङ्खः प्रेङ्खः किमस्ति अत्र उच्यते पूर्वागतक्षरेषु मात्रद्वयानां वृद्धिः द्वितीयस्वरोपरि समाप्यते मात्रद्वयानां वृद्धिं कृत्वा द्वितीयस्वरोपरि समाप्यते अस्योपरि द्वे इत्यस्य संकेतस्य प्रयुज्यते नमनं यस्मिन् प्रथमत्रयः स्वराः भवन्ति तत्र नमनं भवति विनतः यस्य अस्य संकेतः बी अधोभागे तिर्यक रेखा अस्ति एका अथवा अवग्रहः खण्डाकार अस्ति अधोभागे तिर्यक रेखा अस्ति स्वरे क्योपरि स्वरद्वयोपरि उपयुज्यते कर्षणः सप्तमे ऊर्ध्ववाधं गच्छति उत्क्रामः अत्र चत्वारः पञ्च षड् सप्त एते स्वराः प्रयुज्यन्ते संप्रसारणः अत्र द्वौ त्रयः चत्वारः पञ्च
विकृतयः अलङ्काराणि भवन्ति। सामस्वराणां विकासः। सामसंहितायाः द्वे भागे स्तः पूर्वार्चिकोत्तरार्चिकश्च। ऋचां समूह कारणाद् आर्चिकः कथ्यते। यस्मिन् ग्रन्थे एतादृशानाम् आर्चिकाणां संग्रहः तस्या नाम संहिता विद्यते। सामवेदस्य आर्चिक संहितासु उदात्तानुदात्त स्वरितानां त्रयाणां ऋग्वैदिक स्वराणां व्यवहारः क्रियते। सामतन्त्रे उच्यते ऋक्स्वरवत् सामिक स्वराः भवन्ति। उच्यते उदात्ते निषाद गान्धारा वनुदात्त ऋषभ दैवतौ स्वरित प्रभवा हेते षड्ज मध्यम पंचमाः। अस्य अर्थः स्पष्टमस्ति। निषाद गान्धार स्वरयोः आगमनम् उदात्तेन, ऋषभ दैवत स्वरयोः आगमनम् अनुदात्तेन, षड्ज मध्यम पंचम स्वराणाञ्च उत्पत्तिः स्वरितेन च अभवत्। उदात्त स्वरस्योच्चारणम् उच्चैः, अनुदात्त स्वरस्योच्चारणं नीचैः, स्वरित स्वरस्योच्चारणं समाहारैः क्रियन्ते। व्याकरणेऽपि प्राप्यते उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः। तत्रोदात्तः कः? ताल्वादिषु सभागेषु स्थानेषूर्ध्वभागे निष्पन्नो अच उदात्त संज्ञः स्यात्। ताल्वादिषु सभागेषु स्थानेष्वधोभागे निष्पन्नो अच अनुदात्त संज्ञः स्यात्। उदात्त अनुदात्तत्वे वर्णधर्मौ समाह्रियते अस्मिन् स स्वरितः। नारदीय शिक्षानुसारेण एकेन स्वरेण युक्तं गानम् आर्चिकः, द्वाभ्यां स्वराभ्यां युक्तं गानं गाथिकं, त्रयाणाञ्च स्वराणां युक्तं गानं सामिकं भवति। कौथुमीय शाखायां प्रचलितानां सामगानानां स्वरूपाणि इत्थं प्राप्यन्ते। यथा ओगनाई। अस्य कृते आ या हि ई वो ह तो या आ ई, सा सा स, गा गा ग रि मा म मा मा गा ग, तो या आ ई, ग्री णा नो ह, व्य दा तो या आ ई, मा मा गा ग, म मा गा ग, ग मा मा गा ग, तो या आ ई, ना ई हो ता सा आ, मा गा ग, मा म गा मा गा रि, सा आ ई बा आ, औ हो वा रही ई सी, मा गा ग रि गा रि सा, धा धा रि गा रि सा धा। वर्णेल संपादित आरसीय ब्राह्मणस्य भूमिकायां 25 पृष्ठे द्रष्टुं शक्नुवन्ति। सामगानानां स्वराङ्कनम्। सामवेदस्य स्वराङ्कन पद्धतेः स्वकीयं वैशिष्ट्यम् अस्ति। अस्मिन् स्वराणां संकेतार्थम् अङ्कानां प्रयोगः क्रियते। एकः, त्रयः, द्वौ इति क्रमेण उदात्त अनुदात्त स्वरितादीनां प्रयोगः क्रियते। सामवेदस्य गानग्रन्थेषु स्वराङ्कनार्थं प्रथमतः सप्ताङ्कं यावत् प्रयोगाः अक्षराणामुपरि मध्ये च प्राप्यन्ते। येषु स्वरेषु सप्ताङ्कयुक्तः स्वरः कृष्टो भवति। प्रथमतः षट्पर्यन्तं
प्रथम द्वितीय तृतीय चतुर्थ मन्द्राति स्मार्यादि स्वराणांच द्योतकांकाः भवन्ति। एतद् अतिरिक्तम् अन्येषां स्वराणां सांकेतिकार्थानां प्रयोगाः अधोलिखिताः सन्ति। स्वराणां दीर्घकरणार्थम् उ उच्चस्वरस्य प्रतिपादनं करोति, क नीचस्वरस्य प्रतिपादनं करोति। केवलं तिर्यक रेखा भवति यत्र तत्र स्वरस्याभिवृद्धिः अस्ति। अधोभागे एव संकेतः यत्र अस्ति पूर्ववर्ती वर्णस्य ध्वनिः अग्रिम अवग्रहः यावत् प्रचलनम्, अवग्रहः अस्ति पूर्ववर्ती वर्णस्य ध्वनिः प्रचलनम्। उदाहरणम् अत्र अस्ति अग्न आयाहि वीतये गृणानो हव्यदातये निहोता सतसि वर्हिषि। सामयोनिः अग्नयायाहि वीतये गृणानो हव्यदातये निहोता सतसि वर्हिषि। गौतमस्य परकम् अस्ति ओगनायि। आयाहो इ ओ इ तोया इ तोया इ। गृणानोः व्यदा तोया आ इ तोया इ। नाई हो तासा सा हा वा द्वे त्रीणि चत्वारि औहो वा ह्री सि इत्यादि भवति। अनेन प्रकारेण अत्र स्वराणां संकेतः अस्ति। सामस्वराणां विषये अत्र विशदं विवेचनं स्वरपूर्वकम् अस्ति। सामगानानां स्वरूपः। सामगानं द्विविधं, स्वरूपगानं रूपान्तरगानं च। सोमादियज्ञानुष्ठाने गीयमाने यस्य गानं भवति तस्य गानस्य नाम रूपान्तरगानम् अस्ति। यागाद् बहिः पाठादि सम्पादने येषां गानानां प्रयोगः क्रियते तस्य गानस्य नाम रूपान्तरं गानम् अस्ति। उभयोर्मध्ये स्वरूपगानस्य महत्त्वं रूपान्तरगानात् अधिकम् अस्ति। अत्र शस्त्रं स्तोत्रं च प्रयुज्येते। अप्रगीत मंत्र साध्या स्तुतिः शस्त्रम्, प्रगीत मंत्र साध्या स्तुतिः स्तोत्रम्। स्तोत्रस्य द्विधा विभजनं क्रियते। एक त्रिच साध्यम् अनेक त्रिच साध्यं च। एक त्रिचस्य त्रयाणां मंत्राणाम् आवर्तनेन यानि गानानि गीयन्ते तानि एक त्रिच साध्यानि उच्यन्ते। विविधानां त्रिचानां यानि गानानि गीयन्ते तानि अनेक त्रिच साध्यानि उच्यन्ते। आज्य पृष्ठ अग्निष्टोम उक्थ्य षोडशी रात्रिपर्यायादीनि च स्तोत्राणि एक त्रिच साध्यानि उच्यन्ते। अत्र सर्वत्र एकैव त्रिचस्य प्रयोगः प्राप्यते एवं एकैव साम गीयते। त्रीणि पवमान स्तोत्राणि अनेक त्रिच साध्यानि सन्ति। बहिष्पवमान स्तोत्रं त्रिभिः ऋग्भिः सम्पाद्यते। अत्र गायत्र साम अपि आभिः त्रिभिः सम्पाद्यन्ते। माध्यन्दिन पवमानम् अपि अनेक त्रिच सम्पाद्यानि सन्ति। उच्यते पंचदशो माध्यन्दिन पवमानः तथा त्रिच्छन्दो माध्यन्दिन पवमानः। अस्मिन् त्रयाणां छन्दानां गायत्री बृहति त्रिष्टुभस्य च प्रयोगः क्रियते। अस्मिन् गेयानि पंचसामानि भवन्ति। गायत्र साम, आमहीयव साम, रौरव साम, यौधाजय साम, औसन सामानि च। सामवेदे त्रीणि प्रकाराणि सामगानानि प्रतिपादितानि सन्ति। येषां नामानि सन्ति छन्नगानं, लेशगानं, आविर्गानं च। केवलं स्तोभेषु गीयमानानि सामानि छन्नगानं कथ्यन्ते। यथा प्रजापतेर्हृदयम्
अस्य गानस्य संख्या वेयगाने एकम्, अरण्यगाने षड्विंशतिः, ऊह्यगाने पञ्च च सन्ति। स्तोभाक्षरैः सह ऋक्षु गीयमानानि सामानि लेशगानं कथ्यते। स्तोभाक्षररहितानां ऋचाम् उपरि गीयमानानां सामगानानाम् आविगानस्य संज्ञा ज्ञायते। साम्नाम् अन्यविधयोऽपि सन्ति, येषु अन्तर्निधनं बहिर्निधनम् उच्यते। अस्य साम्नः ऋगक्षरम् एव भक्तिभ्याम् उच्चार्यते। तस्य नाम अन्तर्निधनम् अस्ति, यथा यौधाजयम्। अस्मिन् निधने ऋग अक्षरेभ्यः बहिर्भूतानि अक्षराणि सन्ति, अतः बहिर्निधनम् अस्ति। यथा अमहीयमम्, कुत्रापि ऋगक्षरैः सह निधनभक्तिमिश्रिता भवति। यथा वामदेव साम्नि प्रथमपादः कयानश्चित्र आभूवद् प्रस्तावे अस्ति। ऊति सदा वृद्धः सखा कया सचि उद्गीत अस्ति। ष्ठया प्रतिहार अस्ति। वृता उपद्रव तथा हाई निधनम् अस्ति। यथा कयानश्चित्रया भूवदूति सदा वृद्धः सखा कया सचिष्टया वृता। अत्र यागेषु प्रयोगार्थं सामानि पञ्चसप्तवा विभागेषु विभज्यन्ते। अनेन प्रकारेण प्रतिभागस्य संज्ञा विभक्तिरस्ति। कतिपयानां साम्नां पञ्चखण्डानि भवन्ति, कतिपयानां सप्तखण्डानि च भवन्ति। पंचविध सूत्रेषु पंचभक्तानां वर्णनम् अस्ति। प्रस्तावोद्गीत प्रतिहारोपद्रव निधनानि अस्मिन्नेव सम्प्रदायवादीन् आचार्याः हिंकार प्रणवञ्च युञ्जन्ति इत्यनेन सप्तविध सामानि भवन्तीति मंत्र ब्राह्मणे उभे वर्णनं स्तः विभागानां वर्णनं यथा अत्र स्पष्टं अहं करोमि। प्रस्तावः साम्नः अयम् आरंभिको भागो भवति। अस्य आरम्भः हुम् इति विभक्त्या सर्वे ऋत्विजः कुर्वन्ति। बहिष्पवमान स्तोत्रस्य आरम्भे हिंकारस्य स्वतन्त्र सत्ता विद्यते। सायणेन प्रतिपादितः तत्र हिंकारस्त्रिभिरुद्गात्रिभिः कर्तव्यः। मंत्र ब्राह्मणे लिखितमस्ति हिंकार साम्नां रसः कथ्यते। हिंकारः प्रस्ताव भक्ति गायने ओजः प्रददाति। विभिन्नेषु सामसु प्रस्तावस्य अक्षराणि भिन्नाः भिन्नाः। यथा यौक्तास्व प्रभृति 10 सामेषु प्रस्तावः द्वयक्षरं भवति। साम गायत्र क्रौञ्चादि सामसु प्रस्तावः चतुरक्षरात्मको भवति। उद्गीतः इयं भक्तिः उद्गाता गायति। अस्यारम्भे ओम इत्यस्य गानं क्रियते। गानस्यास्य संदर्भे प्राचीनेषु आचार्येष्वपि मतवैभिन्नं प्राप्यते। लाट्यायन श्रौत सूत्रे सर्वेषाम् ओंकार शब्दानाम् अनन्तरं साम्नः प्रथमाक्षरस्य लोपं कुर्यात्। परञ्च शाण्डिल्यस्य मतानुसारेण अस्य लोपस्य आवश्यकता नास्ति। प्रतिहारः सामान्यतः मंत्रस्य अन्तिमे पादे एव प्रतिहार भक्तिर्भवति। विशिष्ट वचनानाम् अभावे मंत्रस्य अन्तिम पादस्य प्रथम 4 अक्षराणि एव प्रतिहारस्य निर्माणं कुर्वन्ति। अस्मिन् अपवादोऽपि प्राप्यते। साम्नामनुसारेण प्रतिहारस्याक्षराणां भेदो भवति। यथा रथन्तर साम्नि पंचाक्षराणि प्रतिहारस्य पूर्ववर्ती स्तोभाः उद्गीतस्यांशो भवति। अस्य गायनम् उद्गाता द्वारा क्रियते। परञ्च ये स्तोभाः प्रतिहारस्यानन्तरं प्रयुक्ताः भवन्ति ते प्रतिहारस्यांग कारणत्वात् प्रतिहर्ता द्वारा गीयते। सामस्वप्यपवादाः सन्ति। अस्य कृते प्रतिहार सूत्रं द्रष्टव्यः।
प्रत्याहार सूत्रे लिखितमस्ति मेधातिथि साम्नि 2 प्रतिहारौ भवतः अच्छिद्र साम्नि 3 प्रतिहाराः भवन्ति। उपद्रवः इयं भक्ति साम्नः चतुर्थी भक्तिरस्ति। अस्य विभक्तेः गायनं मुख्यरूपेण उद्गाता करोति। निधनम् अस्य गायनं प्रस्तोता प्रतिहर्ता उद्गाता च सहैव मिलित्वा कुर्वन्ति। पंचविभक्तिषु सामसु अथवा सप्तविभक्तिषु सामसु अन्तिमं साम निधनम् अस्ति। निधनं द्विधा भवति, अन्तः सामिक निधनं, सामान्तिकं निधनं च। अन्तः सामिक निधने सामगानस्य मध्ये अस्य साम्नः सन्निवेशः क्रियते। यस्य साम्नः प्रयोगः साम्नाम् अन्ते क्रियते तस्य नाम सामान्तिक निधनम् अस्ति। अत्र सामयोनिः विद्यते। अग्न आयाहि वीतये गृणानो हव्यदातये निहोता सतसि बर्हिषि। हूँ ओग्नाई प्रस्तावः ओम आयाहि वीतये गृणानो हव्यदातये उद्गीतः। निहोता सत्सि बर्हिषि ओम प्रतिहारः। निहोता सत्सि व उपद्रवः। रहिषि ओम निधनम्। पंचभक्तीनाम् एकस्मिन्नेव साम्नि प्रयुज्यमाने सति ऋचः स्वरूपेषु नैकानि विकाराणि आगच्छन्ति यानि नामानि सन्ति विकारः, विश्लेषः, विकर्षणः, अभ्यासः, विरामः, स्तोभः, आगम, लोपश्च। साम्नां नामानि। साम्नां नामानि निर्धारणे सामवेदे बहूनि प्रकल्पानि दृश्यन्ते। साम्नां नामानि ऋषीणां नाम्नाम् अनुसारेण दृश्यते। औषण ऋषीणां दृष्टसाम्नः नाम औषणस्साम विद्यते। शाक्टायन ऋषिणा दृष्टसामानि शाकटायन उच्यते। क्रौंच तैत्तिर वासिष्ठ वैश्वामित्र कालेय कलेर ठक इति लिखितमस्ति। कण्वसाम काण्ववत्सस्य साम इत्यादीनि अपि सन्ति। बहूनि सामानि मन्त्रस्य देवताया उपरि नामाङ्कितानि सन्ति। यथा ऐन्द्रसाम कस्यापि देवस्य प्रीतये अपि साम्नां नामानि निर्धार्यन्ते। यथा इन्द्रस्य प्रियं। देवतांगानाम् उपरि अपि साम्नां नामानि प्राप्यन्ते। यथा प्रजापते स्त्रीणि चक्षुंसि अथवा रुद्रस्यार्षभाः। नाम्नां संकेतः विशिष्ट प्रकारेण अपि दृश्यते। यथा अदारसृत्साम्, अवभृत्साम्, ऐधमवाहसाम्, ऐधमहारसाम्, जनित्रसाम्, नाविकसाम्, मोक्षसाम्, वार्त्रघ्नसाम्, वज्रभृत्साम् इत्यादयः। निधनानाम् उपरि अपि साम्नां नामानि प्राप्यन्ते। द्विहिंकारसाम्, दक्षनिधनसाम्, घृतश्चुर्निधनसाम्, मधुश्चुर्निधनसाम्, वसटकारनिधनसाम्, कतिपयानां साम्नां मन्त्रे प्राप्तानां शब्दानाम् उपरि अपि प्राप्यन्ते। यथा सुन्ध्युसाम्, विश्वज्योतिः, साम इत्यादयः। कतिपयानि सामानि कस्यामपि श्रेण्यां नागच्छन्ति। यथा अपामियुषां, दाधिक्नसाम्, आरूढस्वत्साम्, इहवत्साम्। विशेषतानाम् उपरि अपि सामानि दृश्यन्ते। यथा बृहत्साम्, क्षुल्लकसाम्, क्षिप्रसाम् इत्यादि। सामगानानि। बहूनि सामगानानि सन्ति, परञ्चात्र कतिपयानां सामगानानामेव वर्णनं क्रियते। कुत्रापि एकस्य मन्त्रस्यापि बहूनि गानानि सन्ति। संभाव्यते अस्य गानस्य दर्शनं येन ऋषिणा यथाविधि जातं तस्य गानस्य नाम तेन सह संपृक्तो अभवत्। सामान्य उदाहरण रूपेण अत्र दृश्यते ग्रामे वेय प्रकृति गानं कयानश्चित्रया भुवदूति सदावृता सखा कया सचेष्टया वृता। सामवेदे कयानश्चित्रया भुवदूति सदावृता सखा कया सचेष्टया वृता। अस्मिन् प्रथमं गानं, द्वितीयं गानं, तृतीयं गानं, ऊह्यगानम् अनेन प्रकारेण भवति। यतोहि ग्रामे गीयगानम्, आरण्यगानम्, ऊह्यगानम्, ऊह्यगानम्, रहस्यगानं च। अत्र सामवेद संहितायां ग्रामे गीय गाने 97 उत्तर 1100 गानानि कौथुम शाखायां सन्ति। 32 उत्तर 1200 गानानि जैमिनी शाखायां विद्यते।
आरण्यक गानम 94 उत्तर 200 कौथुम शाखायां प्राप्यते, 91 उत्तर 200 जैमिनी शाखायां प्राप्यते। ऊह गानम 26 उत्तर सहस्राणि कौथुम शाखायां, 2 उत्तर 1800 जैमिनी शाखायां। ऊह्य गानम 5+200 कौथुम शाखायां, 55 उत्तर 300 जैमिनी शाखायां प्राप्यते। संपूर्णम योगमस्ति कौथुम शाखायां गानानां 22 उत्तर 27 जैमिनी शाखायाम् अस्ति 81 उत्तर 37। आरण्यक गाने अर्क द्वंद्व व्रत सुक्रिय महानाम्न इत्यादीनि पंच पर्वाणि निर्दिष्टानि सन्ति। ग्रामे गीयगानं वेयगानं कथ्यते, आरण्यगानं छन्दसां कथ्यते, तस्या ऋचा छन्दार्चिकः कथ्यते। आरण्य गानस्य आधारभूता त्रिचः छान्दस्य कथ्यन्ते। अर्क पर्वणां गानानाम् अर्क पदस्यागमन कारणात् अर्क पर्वणः संज्ञा दीयते। द्वन्द्व पर्व साम प्राणापानौ इत्यनेन प्रकारेण द्वन्द्व साम निर्दिश्यते। अनेन प्रकारेण सामगाने बहवः विषयाः प्रतिपादिताः सन्ति। यतोहि वर्तमाने गायनस्य यत् स्वरूपं दृश्यते तस्य पूर्वं स्वरूपम् अर्थात् गायनस्य मूल स्वरूपं सामवेदे वेदात् एव प्राप्यन्ते। अतः सामगानानां ज्ञानं सर्वेषां कृते आवश्यकमस्ति। अत्र इति उक्त्वा एव अहं विरमामि। धन्यवादः। ओम।